याते रुद्र शिवा तनोरघोरा पापनाशिनी यानस्तनुवा शब्दमया गिरिसन्दाभिजाकशीः यामिषङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रदाङ्गुरमाहिगुंसेः पुरुषं जगत् शिवेन वचसा गिरिसाक्षा वदामसि लक्ष्मवंशमना असत् अध्यमोदतसि भक्ता प्रथमो दैव्याभिषक् अहेगुश्च सर्वाण्यभयन् सर्वाश्च यातु धान्यः असो यस्ताम्र अरुण उत बभ्रस्तु मङ्गलः ये क्षेमागो रुद्रा अभितो दिक्षु स्थितास्तः क्रतो वैशाखो हेडनीमहे असो यो वसर्पति नीलग्रीवो विलोहितः उदैनन्दोपादृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानि तदृष्टा विलयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय विपुषे अथो ये अस्य तन्वानो हस्तेभ्यो गरन् नमः प्रवञ्चधन्वनस्वमुभयोरात्रियोर्ध्याम् ऋषवः पराता भगवो वपा अवदत्य धनस्तमो सहस्राक्षसते सुधे विशीर्यशल्यानां मुखा शिवोरस्तुमना भव वेद्यं धनः कपर्दिनो विशल्यो मानवाभूत अनेशन्नस्येषव आपुरस्य निषङ्गतिः यातेः निर्मेढोस्तमहस्ते बभूवदे धनुः तयास्मात् विश्ववत्वमयस्मया परिभुजा नमस्ते अस्मायुधाय नादताय दुष्करे उभाभ्या उदते नमो बाहुभ्यास्तवधन्वने परिते धन्वनो हेतिरस्मान् पुनक्त विश्वतः अथो ये सुनिस्तवारे अस्मन्निधे हितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय कण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपतये नमो नमो ऋष्येभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्मिञ्जराय कृषेमते धीनां ततये नमो नमो बभ्रुषाय विद्याधिनेर्नानां पतये नमो